श्री गणेशाय नमः। अथ श्री ऋणमोचन महागणपति स्तोत्रम्। अस्य श्री ऋणमोचन महागणपति स्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः। श्री ऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम्। रक्तांगं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः। शिराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं। दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं। ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्री गणेश दुर्ग स्तोत्रम्। श्रीकृष्ण उवाच वद शिव महानाथ पार्वती रमणेश्वर दैत्यसंग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यात् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तिदः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां लक्षितो हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः। गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं लक्षे धूम्रवर्णो यदहस्तात् प्रापनासनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः
कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनी डाकनी भूत प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। श्रीगणाधीशस्तोत्रम्। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय दुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगीशाः शान्तिमागता। किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ। गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं। भविष्यति च सौख्यस्य पठति शृण्वति प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। धनधान्यादिकं सर्वं लभते तेन निश्चितं। वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं। भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः। यदि प्रसन्नभावेन वरदोषि गजानन। तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो। भक्तिं देहि दृढां देव त्वदीयैर्पादपङ्कजे। दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं। महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं
कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्रीगणेशदुर्गस्तोत्रम् श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यात् गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तिदः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतो हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षे धूम्रवर्णो यदहस्तात् प्रापनासनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम् श्रीगणाधीशस्तोत्रम् नमस्ते गणनाथाय गणानां पतये नमः भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च
नाभिशेषाय देवाय दुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तुते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तुते। त्वदीयभक्तियोगेन योगीशाः शान्तिमागता। किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ। गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं। भविष्यति च सौख्यस्य पठति शृण्वति प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। धनधान्यादिकं सर्वं लभते तेन निश्चितं। वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं। भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः। यदि प्रसन्नभावेन वरदोषि गजानन। तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो। भक्तिं देहि दृढां देव त्वदीये पादपङ्कजे। दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं। महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं। कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं। रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं। पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं। होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं। चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्रीगणेशदुर्गस्तोत्रम्। श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर। दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तिदः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच
हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतो हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षे धूम्रवर्णो यदहस्तात् प्रापनासनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागमसहस्राणि सुरापानिशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। श्रीगणाधीशस्तोत्रम्। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च नाभिशेषाय देवाय दुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः। अनामयाय सर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगीशाः शान्तिमागता किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ। गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं भविष्यति च सौख्यस्य पठति शृण्वति प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितं। वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं
भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः यदि प्रसन्नभावेन वरदोषि गजानन तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो भक्तिं देहि दृढां देव त्वदीये पादपङ्कजे दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्रीगणेशदुर्गस्तोत्रम् श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तिदः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतो हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षे धूम्रवर्णो यदहस्तात् प्रापनासनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागमसहस्राणि सुरापानिशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः साकनी डाकनी भूता
प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम् श्रीगणाधीशस्तोत्रम् नमस्ते गणनाथाय गणानां पतये नमः भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च नाभिशेषाय देवाय दुण्डिराजाय ते नमः वरदाभयहस्ताय नमः परशुधारिणे नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः अनामयाय सर्वाय सर्वपूज्याय ते नमः सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तु ते आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः अनादये च विघ्नेश विघ्नकर्ते नमो नमः विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते त्वदीयभक्तियोगेन योगीशाः शान्तिमागता किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं भविष्यति च सौख्यस्य पठति शृण्वति प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितं वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः यदि प्रसन्नभावेन वरदोषि गजानन तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो भक्तिं देहि दृढां देव त्वदीये पादपङ्कजे दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं
चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्रीगणेशदुर्गस्तोत्रम्। श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यात् गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तिदः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतो हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षे धूम्रवर्णो यदहस्तात् प्रापनासनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। श्रीगणाधीशस्तोत्रम्। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च नाभिशेषाय देवाय दुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः। अनामयाय सर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश
विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगीशाः शान्तिमागता। किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ। गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं। भविष्यति च सौख्यस्य पठति शृण्वति प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। धनधान्यादिकं सर्वं लभते तेन निश्चितं। वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं। भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः। यदि प्रसन्नभावेन वरदोषि गजानन। तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो। भक्तिं देहि दृढां देव त्वदीये पादपङ्कजे। दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं। महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं। कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं। रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं। पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं। होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं। चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्रीगणेशदुर्गस्तोत्रम्। श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर। दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यात् गुह्यतरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तिदः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे। नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतो हेरम्बः आग्नेयामग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः। गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो
यदहस्तात् प्रापनासनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम् श्रीगणाधीशस्तोत्रम् नमस्ते गणनाथाय गणानां पतये नमः भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च नाभिशेषाय देवाय दुण्डिराजाय ते नमः वरदाभयहस्ताय नमः परशुधारिणे नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः अनामयाय सर्वाय सर्वपूज्याय ते नमः सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तु ते आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः अनादये च विघ्नेश विघ्नकर्ते नमो नमः विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते त्वदीयभक्तियोगेन योगीशाः शान्तिमागता किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं भविष्यति च सौख्यस्य पठति शृण्वति प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितं वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः यदि प्रसन्नभावेन वरदोषि गजानन तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो भक्तिं देहि दृढां देव त्वदीये पादपङ्कजे दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये
महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्रीगणेशदुर्गस्तोत्रम्। श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यात् गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तिदः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां लक्षितो हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः। गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं लक्षे धूम्रवर्णो यदहस्तात् प्रापनासनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। श्रीगणाधीशस्तोत्रम्। नमस्ते गणनाथाय गणानां पतये नमः।
भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च नाभिशेषाय देवाय दुण्डिराजाय ते नमः वरदाभयहस्ताय नमः परशुधारिणे नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः अनामयाय शर्वाय सर्वपूज्याय ते नमः सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तुते आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः अनादये च विघ्नेश विघ्नकर्ते नमो नमः विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तुते त्वदीयभक्तियोगेन योगीशाः शान्तिमागता किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं भविष्यति च सौख्यस्य पठति शृण्वति प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितं वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः यदि प्रसन्नभावेन वरदोषि गजानन तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो भक्तिं देहि दृढां देव त्वदीयैर्पादपङ्कजे दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति श्रीगणेशदुर्गस्तोत्रम् श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यात् गुह्यतरं महत् गणेशदुर्गदिव्यं च
शृणुवक्ष्यामि भक्तिदः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतो हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः गणेश पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षे धूम्रवर्णो यदहस्तात् प्रापनासनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारकशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति न दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। श्रीगणाधीशस्तोत्रम्। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च नाभिशेषाय देवाय दुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे नमस्ते श्रीनिहस्ताय नाभिशेषाय ते नमः। अनामयाय सर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तुते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तुते। त्वदीयभक्तियोगेन योगीशाः शान्तिमागता। किं स्तुवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भवत्स्वामिन् नित्युक्त्वा तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ। गणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं भविष्यति च सौख्यस्य पठति शृण्वति प्रदम्।
भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितं वरं च वदतं देवौ प्रसन्नोऽहं ददामि तं भवतोर्भक्तिभावेन विभुस्तोत्रेण तोषितः यदि प्रसन्नभावेन वरदोषि गजानन तदा नौ पुत्रतां याहि कृतकृत्यो तया विभो भक्तिं देहि दृढां देव त्वदीयैर्पादपङ्कजे दुर्मतिं जहि विघ्नेश त्रैलोक्यं च सुखी कुरु।